प्रियः श्रोतारः आकाशवाण्याः संस्कृत साप्ताहिकी इति श्रव्य संस्कृत पत्रिकायाः अस्मिन् नूतने अंके भवतां सर्वेषां हार्दिकं स्वागतं अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनं अंकमादाय पुनरेकदा उपस्थितः अस्मि अहं पुनीत त्रिपाठी। ऐ सुधी श्रोतारः, अस्मत् संस्कृत भाषायां नीतिपरकाणां उपदेशानां च यानि सूक्तानि ये च श्लोकाः सन्ति तानि सुभाषितानि एव। तेषु सुभाषितमेकं सुमधुरस्वरेण प्रस्तौति मम सहयोगिनी रिंकू जोशी। यदा किञ्चित्योऽहं सजैव मदान्धः समभवम्, तदा सर्वज्ञोऽस्मि यभवदवलिप्तं मम मनः। यदा किञ्चित् किञ्चित् बुधजनसकाशादवगतम्, तदा मूर्खोऽस्मि ते ज्वर इव मदोमि व्यपगतः। अहो सुमधुरं श्रावितम्। मित्राणि अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र सुमधुरस्वरेण लयतालपूर्वकं श्रावयति अस्माकं सहयोगी नरेन्द्रदत्त सेमवालः। पशूना पतिं पापनाशं परेशं गजेन्द्रस्य प्रीतिं वसानं वरेण्यं जटाजूट मध्ये स्फुरद गांगवारिं महादेवमेकं स्मरामि स्मरारिं। महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्यंगभूषं विरूपाक्षमिन्द्वर्कवन्नी त्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम्। मान्याः श्रोतारः, अद्य ज्ञान विज्ञान साक्षात्कार प्रभागे अस्माभिः साकं विशिष्ट संवादाय उपस्थिताः सन्ति प्रसिद्धाः वैयाकरणाः, साहित्य सौहित्य समूर्जित मेधा मण्डिताः, संस्कृत वाङ्मय कविदाः, दिल्ली विश्वविद्यालयस्य अंगभूतस्य मोतीलाल महाविद्यालयस्य संस्कृत विभागस्य आचार्याः प्रोफेसर श्रीवत्स वर्याः। एते संस्कृत जगति नितराम प्रसिद्ध्यन्ति। नमो नमः। अद्य अस्माभिः साकं विशिष्ट संवादाय उपस्थिताः सन्ति दिल्ली विश्वविद्यालयस्य अंगभूतस्य मोतीलाल महाविद्यालयस्य प्राक्तन प्राचार्यः, साम्प्रतिके च संस्कृत विभागस्य विभागाध्यक्षः प्रोफेसर श्रीवत्स वर्यः। एते महावैयाकरणाः संस्कृत जगति स्वकीय मनीषया नितराम प्रसिद्ध्यन्ति। आचार्य वर्यः नमस्कारः। संस्कृत साप्ताहिकी कार्यक्रमे भवताम् हार्दं स्वागतं व्याहरामि आकाशवाणी पक्षतः। ओम नमो नमः। नितराम प्रीतोस्मि भवताम् सत्कारेण, भवते युवकवये धन्यवादः। आचार्यवर्यः, सर्वादौ ज्ञातुमिच्छामि यत् साम्प्रतिके समये यदा सूचना प्रौद्योगिक्याः एव प्राबल्यं सर्वत्र दृश्यते, तदा भारतीय शास्त्र परम्परायाः अध्ययनार्थं संस्कृत वाङ्मयस्य उन्नयनाय च किं विधेयं संस्कृत जगता, किमस्ति अत्र भवताम् अभिमतं, कृपया प्रतिपाद्यताम्। सुष्ठु प्रश्नः उत्थापितः भवता। एषः प्रश्नः अधुना सर्वेषां विदुषां कृते एको महान् प्रश्नः, यतोहि संस्कृत वाङ्मयस्य उन्नयनाय किं विधेयम् अस्मिन् विषये अवश्यं बहुभिः चिन्त्यते। भारतीय शास्त्र परम्परायाः अध्ययनार्थम् अपि के उपायाः विधेयः, एषः अपि एक विचारणीय विषयः। अहम् एवं विचारयामि यत् सरकार इत्यस्य संस्कृत शब्दः वर्तते सर्वकारः, यः सर्वं कर्तुं पारयति सर्वकारः।
यदा भारते वैदेशिकानां आक्रमणम् अभवत् ततः पूर्वम् अत्र सर्वत्रैव संस्कृतभाषायाः प्रचारः प्रसारः आसीत्। संस्कृतशास्त्राणाम् अध्ययनम् अपि प्रचुरम् आसीत्। तत्र किमपि विशेषः प्रयासः करणीयः न भवति स्म। परं यदा एते आगताः एतैः शनैः शनैः अस्माकम् अध्ययनं परम्परा समापिता। अथ च तेषां यत् यः अभिप्रायः आसीत् तस्य अभिप्रायस्य पूर्तये तैः प्रयासः विहितः। यदा यवनः आगताः तैः स्वकीया भाषा प्रचारिता। यस्मिन् देशे सर्वे जनाः संस्कृतज्ञाः आसन् तेषां मध्ये यदि कस्याश्चित् वैदेशिकभाषायाः प्रचारः भवितुम् अर्हति तर्हि या भाषा पूर्वकालतः निरन्तरम् अत्र प्रचलिता वर्तते तस्याः भाषायाः उन्नयनाय तस्य पुनश्च अध्ययनार्थं के उपायाः विधेयाः इत्यपि यदि चिन्तायाः विषयः तर्हि अयम् एव चिन्ता विषयः। आङ्ग्लाः अत्र आगताः, कश्चिदपि अत्र आङ्ग्लभाषां न जानाति स्म, परं तेषां प्रयासेन अद्य सर्वत्र जनाः आङ्ग्लभाषां शिक्षितुम्, आङ्ग्लभाषां पठितुम्, आङ्ग्लभाषामाध्यमेन आजीविकां प्राप्तुं प्रयतमानाः दृश्यन्ते। मम अभिप्रायः अयम् अस्ति यत् सर्वकारेण एवं विधाः उपायाः विधातव्याः। संस्कृत अध्ययनार्थं सर्वकारेण संस्कृतविश्वविद्यालयाः, महाविद्यालयाः, पाठशालाः, बह्व्यः संस्थाः प्रचाल्यन्ते, परन्तु तत्र छात्राः आकर्षिताः न भवन्ति। तत्र कारणम् अस्ति यत् ते विचारयन्ति यत् संस्कृतं पठित्वा अस्माभिः किं कर्तव्यं भविष्यति। अस्य कृते सर्वकारेण एव काचित् व्यवस्था विधातव्या। विशेष अस्तु महोदय, भवद्भिः सुष्ठु प्रतिपादितम्। साम्प्रतम् आचार्यः अद्य द्वितीयः प्रश्नः अत्र समुदेति। आचार्यवर्यः, आधुनिके काले प्रकृति पर्यावरण प्रदूषणस्य समस्या अतिशय भीषणा वर्तते। विश्वस्तरे प्रदूषणस्य निदानार्थं विविधाः प्रयत्नाः विधीयन्ते, परं समाधानं तु नैव दृश्यते। अत्राहं ज्ञातुमिहे यत् अस्माकं पुराचीन वेदोपनिषत्सु प्रतिपादिता प्रकृति पर्यावरण रक्षण विषयिणी चेतना कीदृशी वर्तते, साम्प्रतिके तस्याः किम् उपयोगित्वमस्ति, कृपया तद्विषयेऽपि किञ्चित् प्रतिपाद्यताम्। शोभनम् एवम् अस्ति भगवन् यत् भारतीय परम्परा प्रकृति परम्परा वर्तते। अत्रत्या जीवनशैली प्रकृतिम् आश्रित्य एव आसीत्। अत्र जनाः प्रकृत्या सह तादात्म्यं धारयन्तः जीवन्ति स्म। यत्र अस्माभिः बहुधा तत्र शास्त्रेषु साहित्येषु पठ्यते एव यत् वैदिककालात् सप्तविंशतितमशताब्दिपर्यन्तं यापि संस्कृतरचनाः दृश्यन्ते तासु सर्वासु रचनासु प्रकृतिविषये बहु कोमला प्रवृत्ति दृश्यते। तत्र प्रकृत्या सह सहचारिणी इव व्यवह्रियते। वयं पुराणेषु अपि पश्यामः, अस्मिन् विषये मम लेखाः अपि सन्ति, यजुर्वेदे वन्यजीवनम् इत्याख्यः एकः लेखः वर्तते। तत्र दृश्यते यत् यजुर्वेदस्य समये राज्ञा वनानां संरक्षणाय वनाधिकारी नियुक्तव्यः इत्येवं प्रसङ्गः तत्र दृश्यते। तत्र एकम् उदाहरणम् एवम् अपि आगतं यत् औषधिसङ्कलनाय पादपः मूलतः न उच्छेदनीयाः एवं तत्र शङ्कितः वर्तते। तत्र पुराणेषु अपि अस्माभिः बहुधा श्रूयते यत् दशपुत्र समो वृक्षः, अर्थात् दशपुत्राणां पालने यत् पुण्यं प्राप्यते एकस्य वृक्षस्य पालने तदेव पुण्यं प्राप्यते। अस्य अयम् अभिप्रायः यत् अस्माकं जीवनपद्धति प्रकृत्यानुसारम् एव आसीत्। अस्तु आचार्य, निश्चयेन प्राचीन प्रकृतेः आराधना पद्धतिः पर्यावरणस्य सर्वाङ्गीण विकासे संस्कृतस्य च विस्तारे अत्यधिका लाभप्रदा सिद्धा भविष्यति। श्रीवत्सवर्या, भारतीय जीवनस्य अङ्गम् प्रत्यङ्गम् संस्कृत साहित्य प्रतिपादित विषयैः सुभाषितमस्ति, किन्तु तथापि सम्प्रति संस्कृताध्ययने यूनाम् औदासीन्यम् परिलक्ष्यते, अस्य किम् कारणम् भाव्यते भवद्भिः? सम्यक् भवन् भगवन्। एवमस्ति यत् अधुना
आधुनिक विषयाणां प्राबल्यं दृश्यते। अस्य कारणात् एव अद्यतनीयः यूनः आधुनिकान् विषयान् प्रति आकृष्टः दृश्यन्ते। यदा संस्कृतभाषा, संस्कृतसाहित्यं, संस्कृतस्य ज्ञानविज्ञानं जनेषु प्रसृतं भविष्यति तदा अवश्यं तेषां ध्यानम् अस्मिन् विषये आगमिष्यति एवम् अहं विचारयामि। अत्र एतदपि ध्यातव्यं यत् संस्कृतभाषा एका सरला, रुचिरा, मधुरा च भाषा वर्तते। ये जनाः कार्यकर्तारः, अध्यापकाः अस्मिन् क्षेत्रे संलग्नाः सन्ति तैः यत्र तत्र क्वचिदपि गमनागमनं कुर्वन्ति, सर्वत्र यदि सरलं संस्कृतं सम्भाषयेरन् तदा जनानां ध्यानं तत्र आकृष्टं भवति। अतः यदि संस्कृतज्ञाः स्वव्यवहारे संस्कृतभाषां सर्वत्र प्रयुक्तां कुर्युः तर्हि निश्चितरूपेण जनाः आगमिष्यन्ति, अस्मिन् विषये आकृष्टाः भविष्यन्ति। अन्यच्च अहम् एतद् अपि विचारयामि यत् आजीविका विषये अपि ध्यानं देयं स्यात् सर्वकारेण। विद्यालयेषु यावत्पर्यन्तं प्राथमिककक्षासु संस्कृताध्ययनस्य सम्यक् व्यवस्था न भविष्यति, संस्कृताध्येतॄणां कृते सेवाकार्यं न लप्स्यते, तावत्पर्यन्तं जनाः कथम् आकृष्टाः भविष्यन्ति। अतः कासुचिदपि कक्षासु निश्चितरूपेण अनिवार्यतया संस्कृतस्य पाठनं करणीयं स्यात्। अनेन सेवा लप्स्यते चेत् जनाः अपि निश्चितम् आकृष्टाः भविष्यन्ति, युवानः अपि आकृष्टाः भविष्यन्ति। अस्तु आचार्यः। महोदय, एवं मान्यते यत् संस्कृताध्ययने केवलं रटनमेव भवति, किमर्थम् एषा संस्कृतभाषा एवम् आक्षिप्यते? संस्कृतस्य अध्यापकत्वेन अस्मिन् विषये भवतां किमस्ति चिन्तनम्? संस्कृतभाषायाः सरलीकरणाय उपायः विधेयः। रटनं तु तेषां कृते अस्ति ये संस्कृतस्य विषयाणां गाम्भीर्यम् अध्येतुं, ज्ञातुं वा इच्छन्ति। ये केवलं भाषां ज्ञातुं, भाषां व्यवहर्तुं इहन्ते तेषां कृते रटनस्य आवश्यकता नास्ति। भाषा भाषणात् भवति, या भाष्यते सा एव भाषा भवति। अत्र रटनस्य प्रभावः अत एव दृश्यते यत् वयं भाषां न भाषामहे, अतः जनानां कृते एतत् कठिनम् अनुभूयते। यदि सर्वेषां जनानां संस्कृतज्ञानां च व्यवहारः संस्कृतमयः भविष्यति, जनाः वारं वारं संस्कृतशब्दान् श्रोष्यन्ति, तर्हि निश्चितरूपेण तेषां कृते भाषा सरला इव भविष्यति। अन्यच्च मम यद् अनुभवः अस्ति, अहम् एतत् पश्यामि यद् कक्षासु मया यदा अतिसरलभाषया संस्कृते अध्याप्यते तदा छात्राः बहु सम्यक्तया भाषां बोधन्ति। अतः एवं नास्ति यद् तेषां कृते रटनम् एव एकः एव उपायः अस्ति। रटनं भविष्यति चेत् शनैः शनैः ते विषयस्य गाम्भीर्यं ज्ञास्यन्ति, संस्कृतस्य अध्ययनाय विशिष्टाध्ययनाय प्रवृत्ताः भविष्यन्ति। नूनम् आचार्यः, अत्र संस्कृतस्य सारल्यं भवद्भिः प्रतिपादितं यत् सारल्येन एव जनाः रटनं विनैव संस्कृतं शिक्षितुमर्हन्ति। प्रियाः श्रोतारः, आकाशवाण्याः संस्कृत साप्ताहिकी इति श्रव्य संस्कृत पत्रिकायाः अस्मिन् नूतने अंके भवतां सर्वेषां हार्दिकं स्वागतम्, अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनं अंकमादाय पुनरेकदा उपस्थितः अस्मि अहं पुनीत त्रिपाठीः। अयि सुधी श्रोतारः, अस्मत् संस्कृत भाषायां नीतिपरकाणां उपदेशानां च यानि सूक्तानि ये च श्लोकाः सन्ति तानि सुभाषितानि एव। तेषु सुभाषितमेकं सुमधुरस्वरेण प्रस्तौति मम सहयोगिनी रिंकू जोशी। यदा किञ्चित्योऽहं गजैव मदान्धासमभवम्, तदा सर्वज्ञोऽस्मि यभवदवलिप्तं मम मनः। यदा किञ्चित्
जन सकाशादवगतम् तदा मूर्खोऽस्मि ते ज्वर इव मदोमि व्यपगतः अहो सुमधुरम् श्रावितम्। मित्राणि अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति यत्र सुमधुरस्वरेण लयतालपूर्वकं श्रावयति अस्माकं सहयोगी नरेन्द्रदत्त सेमवालः। पशूना पतिं पापनाशं परेशं गजेन्द्रस्य प्रीतिं वसानं वरेण्यं जटाजूट मध्ये स्फुरद गांगवारिं महादेवमेकं स्मरामि स्मरारिं महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्यंगभूषं विरूपाक्षमिन्द्वर्कवन्नी त्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम्। मान्याः श्रोतारः अद्य ज्ञान विज्ञान साक्षात्कार प्रभागे अस्माभिः साकं विशिष्ट संवादाय उपस्थिताः सन्ति प्रसिद्धाः वैयाकरणाः साहित्य सौहित्य समूर्जित मेधा मण्डिताः संस्कृत वाङ्मय कविदाः दिल्ली विश्वविद्यालयस्य अंगभूतस्य मोतीलाल महाविद्यालयस्य संस्कृत विभागस्य आचार्याः प्रोफेसर श्रीवत्स वर्याः एते संस्कृत जगति नितराम प्रसिद्ध्यन्ति। नमो नमः। अद्य अस्माभिः साकं विशिष्ट संवादाय उपस्थिताः सन्ति दिल्ली विश्वविद्यालयस्य अंगभूतस्य मोतीलाल महाविद्यालयस्य प्राक्तन प्राचार्याः साम्प्रतिके च संस्कृत विभागस्य विभागाध्यक्षः प्रोफेसर श्रीवत्स वर्याः। एते महावैयाकरणाः संस्कृत जगति स्वकीय मनीषया नितराम प्रसिद्ध्यन्ति। आचार्य वर्याः नमस्कारः। संस्कृत साप्ताहिकी कार्यक्रमे भवताम् हार्दम् स्वागतम् व्याहरामि आकाशवाणी पक्षतः। ओम नमो नमः। नितराम् प्रीतोस्मि भवताम् सत्कारेण। भवते युवकवये धन्यवादः। आचार्यवर्यः, सर्वादौ ज्ञातुमिच्छामि यत् साम्प्रतिके समये यदा सूचना प्रौद्योगिक्याः एव प्राबल्यम् सर्वत्र दृश्यते तदा भारतीय शास्त्र परम्परायाः अध्ययनार्थम् संस्कृत वाङ्मयस्य उन्नयनाय च किं विधेयं संस्कृत जगता, किमस्ति अत्र भवताम् अभिमतम्, कृपया प्रतिपाद्यताम्। सुष्ठु प्रश्नः उत्थापितः भवता। एषः प्रश्नः अधुना सर्वेषां विदुषां कृते एको महान् प्रश्नः, यतोहि संस्कृत वाङ्मयस्य उन्नयनाय किं विधेयम् अस्मिन् विषये अवश्यं बहुभिः चिन्त्यते। भारतीय शास्त्र परम्परायाः अध्ययनार्थम् अपि के उपायाः विधेयः, एषः अपि एकः विचारणीय विषयः। अहम् एवं विचारयामि यत् सर्कार इत्यस्य संस्कृत शब्दः वर्तते सर्वकारः, यः सर्वं कर्तुं पारयति सर्वकारः। यदा भारते वैदेशिकानाम् आक्रमणम् अभवत् ततः पूर्वम् अत्र सर्वत्रैव संस्कृतभाषायाः प्रचारः प्रसारः आसीत्। संस्कृतशास्त्राणाम् अध्ययनम् अपि प्रचुरम् आसीत्। तत्र किमपि विशेषः प्रयासः करणीयः न भवति स्म। परं यदा एते आगताः, एतैः शनैः शनैः अस्माकम् अध्ययन परम्परा समापिता, अथ च तेषां यत् यः अभिप्रायः आसीत् तस्य अभिप्रायस्य पूर्तये तैः प्रयासः विहितः। यदा यवनः आगताः तैः स्वकीया भाषा प्रचारिता। यस्मिन् देशे सर्वे जनाः संस्कृतज्ञाः आसन् तेषां मध्ये यदि कस्याश्चित् वैदेशिकभाषायाः प्रचारः भवितुम् अर्हति तर्हि या भाषा पूर्वकालतः निरन्तरम् अत्र प्रचलिता वर्तते तस्याः भाषायाः उन्नयनाय तस्य पुनश्च अध्ययनार्थं के उपायाः विधेयाः इत्यपि यदि चिन्तायाः विषयः,
तर्हि अयम् एव चिन्ता विषयः। आङ्ग्लः अत्र आगतः, कश्चिदपि अत्र आङ्ग्लभाषां न जानाति स्म, परं तेषां प्रयासेन अद्य सर्वत्र जनाः आङ्ग्लभाषां शिक्षितुम्, आङ्ग्लभाषां पठितुम्, आङ्ग्लभाषामाध्यमेन आजीविकां प्राप्तुं प्रयतमानः दृश्यन्ते। मम अभिप्रायः अयम् अस्ति यत् सर्वकारेण एवं विधाः उपायाः विधातव्याः। संस्कृत अध्ययनार्थं सर्वकारेण संस्कृत विश्वविद्यालयाः, महाविद्यालयाः, पाठशालाः, बह्व्यः संस्थाः प्रचाल्यन्ते, परन्तु तत्र छात्राः आकर्षिताः न भवन्ति। तत्र कारणम् अस्ति यत् ते विचारयन्ति यत् संस्कृतं पठित्वा अस्माभिः किं कर्तव्यं भविष्यति। अस्य कृते सर्वकारेण एव काचित् व्यवस्था विधातव्या। विशेष अस्तु महोदय, भवद्भिः सुष्ठु प्रतिपादितम्। साम्प्रतम् आचार्यः अद्य द्वितीयः प्रश्न अत्र समुदेति। आचार्यवर्यः, आधुनिके काले प्रकृति पर्यावरण प्रदूषणस्य समस्या अतिशय भीषणा वर्तते। विश्वस्तरे प्रदूषणस्य निदानार्थं विविधाः प्रयत्नाः विधीयन्ते, परं समाधानं तु नैव दृश्यते। अत्राहं ज्ञातुमिहे यत् अस्माकं पुराचीन वेदोपनिषत्सु प्रतिपादिता प्रकृति पर्यावरण रक्षण विषयिणी चेतना कीदृशी वर्तते, साम्प्रतिके तस्याः किम् उपयोगित्वमस्ति, कृपया तद्विषयेऽपि किञ्चित् प्रतिपाद्यताम्। शोभनम् एवम् अस्ति भगवन्, यत् भारतीय परम्परा प्रकृति परम्परा वर्तते, अत्रत्या जीवनशैली प्रकृतिम् आश्रित्य एव आसीत्। अत्र जनाः प्रकृत्या सह तादात्म्यं धारयन्तः जीवन्ति स्म, यत्र अस्माभिः बहुधा तत्र शास्त्रेषु साहित्येषु पठ्यते एव यत् वैदिककालात् सप्तविंशतितमशताब्दिपर्यन्तं यापि संस्कृतरचनाः दृश्यन्ते तासु सर्वासु रचनासु प्रकृतिविषये बहु कोमला प्रवृत्ति दृश्यते। तत्र प्रकृत्या सह सहचारिणी इव व्यवह्रियते। वयं पुराणेषु अपि पश्यामः, अस्मिन् विषये मम लेखाः अपि सन्ति, यजुर्वेदे वन्यजीवनम् इत्याख्यः एकः लेखः वर्तते। तत्र दृश्यते यत् यजुर्वेदस्य समये राज्ञा वनानां संरक्षणाय वनाधिकारी नियुक्तव्यः इत्येवं प्रसङ्गः तत्र दृश्यते। तत्र एकम् उदाहरणम् एवम् अपि आगतं यत् औषधिसङ्कलनाय पादपः मूलतः न उच्छेदनीयाः, एवं तत्र सङ्केतः वर्तते। तत्र पुराणेषु अपि अस्माभिः बहुधा श्रूयते यत् दशपुत्र समो वृक्षः, अर्थात् दशपुत्राणां पालने यत् पुण्यं प्राप्यते एकस्य वृक्षस्य पालने तदेव पुण्यं प्राप्यते। अस्य अयम् अभिप्रायः यत् अस्माकं जीवनपद्धति प्रकृत्यानुसारम् एव आसीत्। अस्तु आचार्य, निश्चयेन प्राचीन प्रकृतेः आराधना पद्धतिः पर्यावरणस्य सर्वाङ्गीण विकासे संस्कृतस्य च विस्तारे अत्यधिका लाभप्रदा सिद्धा भविष्यति। श्रीवत्सवर्या, भारतीय जीवनस्य अङ्गं प्रत्यङ्गं संस्कृत साहित्य प्रतिपादित विषयैः सुभाषितमस्ति, किन्तु तथापि सम्प्रति संस्कृताध्ययने यूनाम् औदासीन्यं परिलक्ष्यते, अस्य किं कारणं भाव्यते भवद्भिः? सम्यक् भगवन्। एवमस्ति यत् अधुना आधुनिकविषयाणां प्राबल्यं दृश्यते, अस्य कारणात् एव अद्यतनीयाः यूनः आधुनिकान् विषयान् प्रति आकृष्टः दृश्यन्ते। यदा संस्कृतभाषा, संस्कृतसाहित्यं, संस्कृतस्य ज्ञानविज्ञानं जनेषु प्रसृतं भविष्यति तदा अवश्यं तेषां ध्यानम् अस्मिन् विषये आगमिष्यति एवमहं विचारयामि। अत्र एतदपि ध्यातव्यं यत् संस्कृतभाषा एका सरला, रुचिरा, मधुरा च भाषा वर्तते। ये जनाः कार्यकर्तारः, अध्यापकाः अस्मिन् क्षेत्रे संलग्नाः सन्ति तैः यत्र तत्र क्वचिदपि गमनागमनं कुर्वन्ति, सर्वत्र यदि सरलं संस्कृतं सम्भाषयेरन् तदा जनानां ध्यानं तत्र आकृष्टं भवति। अतः यदि संस्कृतज्ञाः स्वव्यवहारे संस्कृतभाषां सर्वत्र प्रयुक्तां कुर्युः तर्हि निश्चितरूपेण जनाः
आगमिष्यन्ति अस्मिन् विषये आकृष्टः भविष्यन्ति। अन्यत्र अहम् एतदपि विचारयामि यत् आजीविका विषये अपि ध्यानं देयं स्यात् सर्वकारेण। विद्यालयेषु यावत् पर्यन्तं प्राथमिक कक्षासु संस्कृताध्ययनस्य सम्यक् व्यवस्था न भविष्यति, संस्कृताध्येतॄणां कृते सेवाकार्यं न लप्स्यते, तावत्पर्यन्तं जनाः कथम् आकृष्टाः भविष्यन्ति। अतः कासुचिदपि कक्षासु निश्चितरूपेण अनिवार्यतया संस्कृतस्य पाठनं कारणीयं करणीयं स्यात्। अनेन सेवा लप्स्यते चेत् जनाः अपि निश्चितम् आकृष्टाः भविष्यन्ति, युवानः अपि आकृष्टाः भविष्यन्ति। अस्तु आचार्यः। महोदय, एवं मान्यते यत् संस्कृताध्ययने केवलं रटनमेव भवति, किमर्थम् एषा संस्कृतभाषा एवम् आक्षिप्यते? संस्कृतस्य अध्यापकत्वेन अस्मिन् विषये भवतां किमस्ति चिन्तनम्? संस्कृतभाषायाः सरलीकरणाय उपायः विधेयः। रटनं तु तेषां कृते अस्ति ये संस्कृतस्य विषयाणां गाम्भीर्यम् अध्येतुं ज्ञातुं वा इच्छन्ति। ये केवलं भाषां ज्ञातुं भाषां व्यवहर्तुम् इहन्ते तेषां कृते रटनस्य आवश्यकता नास्ति। भाषा भाषणात् भवति, या भाष्यते सा एव भाषा भवति। अत्र रटनस्य प्रभावः अत एव दृश्यते यत् वयं भाषां न भाषामहे, अतः जनानां कृते एतत् कठिनम् अनुभूयते। यदि सर्वेषां जनानां संस्कृतज्ञानां च व्यवहारः संस्कृतमयः भविष्यति, जनाः वारं वारं संस्कृतशब्दान् श्रोष्यन्ति, तर्हि निश्चितरूपेण तेषां कृते भाषा सरला इव भविष्यति। अन्यत्र मम यद् अनुभवः अस्ति, अहम् एतत् पश्यामि यद् कक्षासु मया यदा अतिसरलभाषया संस्कृते अध्याप्यते तदा छात्राः बहु सम्यक्तया भाषां बोधन्ति। अतः एवं नास्ति यद् तेषां कृते रटनम् एव एकः एव उपायः अस्ति। रटनं भविष्यति चेत् शनैः शनैः ते विषयस्य गाम्भीर्यं ज्ञास्यन्ति, संस्कृतस्य अध्ययनाय विशिष्टाध्ययनाय प्रवृत्ताः भविष्यन्ति। नूनमाचार्यः, अत्र संस्कृतस्य सारल्यं भवद्भिः प्रतिपादितं यत् सारल्येन एव जनाः रटनं विनैव संस्कृतं शिक्षितुमर्हन्ति। सम्प्रति आचार्यवर्यः, किमपि भवतां सारस्वत साधना विषयकं वैयक्तिकं प्रश्नं पृच्छामि तावत्। निज सारस्वत जीवने सर्वाधिकं महत्वपूर्णं साहित्यिकम् अनुष्ठानं किम् अनुष्ठितं भवद्भिः? श्रोतृजनेभ्य विज्ञाप्यतां कृपया। सम्यक् अस्ति भगवन्। मया तु अस्मिन् विषये बहु कार्यं कृतमस्ति। एकं मया पुस्तकमपि लिखितमस्ति, संस्कृत सम्भाषण शिक्षकम् इति। अत्र 15 पाठैः जनाः ये संस्कृतं किमपि न जानन्ति तेपि एतत् पठित्वा किञ्चित् किञ्चित् वक्तुं पारयिष्यन्ति। अस्माभिः एकम् अन्यदपि पुस्तकम् अत्र निर्मितमस्ति, संस्कृत व्याकरण प्रवेशिका। एतत् पुस्तकद्वयं तु संस्कृतशिक्षणाय वर्तते। मम रुचिविषयस्तु वाक्यपदीयं वर्तते। वाक्यपदीयविषये मम 3 ग्रन्थाः सन्ति, तत्र संस्कृतव्याकरणदर्शने हेलाराजस्य योगदानं, स्वपज्ञवृत्ति कस्य अस्ति इति अपि विश्लेषणात्मकम् एकं पुस्तकमस्ति। वाक्यपदीयस्य सम्बन्धसमुद्देशस्य व्याख्या अपि मया विहिता अस्ति। वाक्यपदीयस्य द्वितीयकाण्डं यद् वर्तते वाक्यकाण्डम्, अस्य काण्डस्य स्वपज्ञवृत्त्याः व्याख्या अपि मया आरब्धा आसीत्। 75 मया तत्र व्याख्या कृता अपि अस्ति। यदा समयः लप्स्यते अस्मिन् विषये मया किमपि विशिष्टाध्ययनं कर्तव्यं भविष्यति। बहु गूढः विषयः, तत्र समाधौ यथा एकाग्रता अपेक्षते तथैव वृत्त्याः अध्ययने साधना अपेक्षते। अतः कदाचित् अहम् एतत् कार्यं कर्तुम् इच्छामि। अस्तु अस्तु आचार्य, भवद्भिः तु महती सारस्वत साधना समाराधिता अस्ति। आचार्यवर्यः, भवद्भिः संस्कृतस्य महान् प्रसारः अद्य साक्षात्कारे प्रदर्शितः, संस्कृतानुरागिणाम् उत्साहः च वर्धितः। एतदर्थं वयं सर्वे भवद्भ्यः हार्दभावेन धन्यता वचांसि निवेदयामः। नमो नमः। ओम् समस्त आकाशवाणी दलाय मम धन्यवादः। अस्तु, नमो नमः। नमो नमः।
ऐरसिकाः श्रोतारः, अद्य बालवल्लरी प्रभागे मम सहयोगिनी निधि तिवारी प्रस्तौति रुचिकराम् एकाम् प्रहेलिकाम्। प्रियाः बालाः, अद्य अहम् एकाम् प्रहेलिकाम् कथयामि। शृण्वन्तु एताम्। मेघश्यामोऽस्मि नो कृष्णो, महाकायो न पर्वतः, बलिष्ठोऽस्मि न भीमोऽस्मि, को अस्मि अहम् नासिकाकरः। उत्तरमस्ति गजः। धन्यवादाः। अहो रुचिकरा प्रहेलिका। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रैक्यद्योतकं भाषा संगमम्। प्रथमं वाक्यमस्ति भवती कुतः आगच्छति। पहला वाक्य है आप कहाँ से आ रही हैं। कुमाऊनी में आफू कैति बे आमच्छा। द्वितीयं वाक्यमस्ति अहम वाराणसी तः आगच्छामि। दूसरा वाक्य है मैं वाराणसी से आ रही हूँ। कुमाऊनी में मैं वाराणसी बे आमुयु। तृतीयं वाक्यमस्ति कृपया वाराणसी यात्रायाः कानिचित संस्मरणानि विज्ञापयतु। तीसरा वाक्य है कृपया वाराणसी यात्रा के कुछ संस्मरण बताएं। कुमाऊनी में बनारस जय क्व याद बता दियो। धन्यवादाः। ऐ श्रोतारः, संप्रति साप्ताहिकी वार्ता प्रभागे प्रस्तुयते साप्ताहिकः वैश्विकः वृत्तान्तः। अशेषे जगतः साप्ताहिकी वार्ता आदाय उपस्थिता अस्ति अस्मदीय सहयोगिनी सुषमा शर्मा। भारत देशेन सुरक्षा कारणान् आलक्ष्य कनाडा देशीय नागरिकाणां कृते ई पारगमन पत्र सेवाः अस्थायी रूपेण निलंबिताः जाताः। राज्यसभायां महिला आरक्षण विधेयके चर्चा जाता। लोकसभायां विभिन्न दलीय सदस्याः चंद्रयान तृतीय इति मिशन सुसफलतायै वैज्ञानिकाः अभिनन्दिताः प्रशंसिताः च। राष्ट्रपतिना श्रीमती द्रौपदी मुर्मू वर्येण ग्रेटर नोएडा क्षेत्रे इंडिया एक्सपो सेंटर मार्ट च इत्येतयोः स्थलयोः प्रथम उत्तर प्रदेश अन्ताराष्ट्रिय व्यापार शो इति शुभारम्भितः। प्रियाः श्रोतारः, कार्यक्रमस्य नूतनतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कृतज्ञतां प्रकटयामः। भवन्तः कार्यक्रम सम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं च प्रार्थ्यन्ते। अस्माकं ईमेल संकेतो वर्तते sanskritsaptahiki@gmail.com इति। साम्प्रतं तु समागता अस्ति अस्य अंकस्य विरामवेला। प्रयाणाय च सम्प्रति अनुज्ञापयन्तु भवन्तः। आगामि सप्ताहे नवमेकं रंजकं अंकमादाय यथासमयं पुनर्मिलामः। तावत्पर्यन्तं सर्वेभ्यः सादरं अभिवादनं। भवतु तावत् शुभं मंगलञ्च। सम्प्रति आचार्यवर्यः, किमपि भवतां सारस्वतसाधना विषयकं वैयक्तिकं प्रश्नं पृच्छामि तावत्। निज सारस्वत जीवने सर्वाधिकं महत्वपूर्णं साहित्यिकम् अनुष्ठानं किम् अनुष्ठितं भवद्भिः? श्रोतृजनेभ्यः विज्ञाप्यतां कृपया। सम्यगस्ति भगवन्। मया तु अस्मिन् विषये बहु कार्यं कृतमस्ति। एकं मया पुस्तकमपि लिखितमस्ति संस्कृत सम्भाषण शिक्षकम् इति। अत्र पञ्चदश पाठैः जनाः ये संस्कृतं किमपि न जानन्ति तेपि एतत् पठित्वा किञ्चित् किञ्चित् वक्तुं पारयिष्यन्ति। अस्माभिः एकम् अन्यदपि पुस्तकम् अत्र निर्मितमस्ति संस्कृतव्याकरणप्रवेशिका। एतत् पुस्तकद्वयं तु संस्कृतशिक्षणाय वर्तते। मम रुचिविषयस्तु वाक्यपदीयं वर्तते। वाक्यपदीयविषये मम त्रयः ग्रन्थाः सन्ति। तत्र संस्कृतव्याकरणदर्शने हेलाराजस्य योगदानं, स्वपज्ञवृत्ति कस्य अस्ति इति अपि विश्लेषणात्मकम् एकं पुस्तकमस्ति। वाक्यपदीयस्य सम्बन्ध समुद्देशस्य व्याख्या अपि मया विहिता अस्ति। वाक्यपदीयस्य द्वितीयकाण्डं यद्वर्तते वाक्यकाण्डम्,
अस्य काण्डस्य स्वपग्यवृत्त्याः व्याख्या अपि मया आरब्धा आसीत्। पञ्चसप्तति कारिकापर्यन्तं मया तत्र व्याख्या कृता अपि अस्ति। यदा समयः लप्स्यते अस्मिन् विषये मया किमपि विशिष्टाध्ययनं कर्तव्यं भविष्यति। बहु गूढः विषयः, तत्र समाधौ यथा एकाग्रता अपेक्षते तथैव वृत्त्याः अध्ययने साधना अपेक्षते। अतः कदाचित् अहम् एतत् कार्यं कर्तुम् इच्छामि। अस्तु अस्तु आचार्य, भवद्भिः तु महती सारस्वत साधना समाराधिता अस्ति। आचार्यवर्य, भवद्भिः संस्कृतस्य महान् प्रसारः अद्य साक्षात्कारे प्रदर्शितः, संस्कृतानुरागिणाम् उत्साह च वर्धितः। एतदर्थं वयं सर्वे भवद्भ्यः हार्दभावेन धन्यता वचांसि निवेदयामः। नमो नमः। ओम् समस्त आकाशवाणी दलाय मम धन्यवादः। अस्तु नमो नमः। नमो नमः। ऐरसिकाः श्रोतारः, अद्य बालवल्लरी प्रभागे मम सहयोगिनी निधि तिवारी प्रस्तौति रुचिकराम् एकाम् प्रहेलिकाम्। प्रियाः बालाः, अद्य अहम् एकाम् प्रहेलिकाम् कथयामि। शृण्वन्तु एताम्। मेघश्यामोऽस्मि नो कृष्णो, महाकायो न पर्वतः, बलिष्ठोऽस्मि न भीमोऽस्मि, को अस्मि अहम् नासिकाकरः। उत्तरमस्ति गजः। धन्यवादाः। अहो रुचिकरा प्रहेलिका। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता बेतालः प्रस्तौति राष्ट्रैक्यद्योतकं भाषा संगमम्। प्रथमं वाक्यमस्ति, भवती कुतः आगच्छति। पहला वाक्य है, आप कहाँ से आ रही हैं? कुमाऊनी में आफू कैती बे आमच्छा। द्वितीयं वाक्यमस्ति, अहम वाराणसीतः आगच्छामि। दूसरा वाक्य है, मैं वाराणसी से आ रही हूँ। कुमाऊनी में मैं वाराणसी बे आमोयु। तृतीयं वाक्यमस्ति, कृपया वाराणसी यात्रायाः कानिचित् संस्मरणानि विज्ञापयतु। तीसरा वाक्य है, कृपया वाराणसी यात्रा के कुछ संस्मरण बताएं। कुमाऊनी में बनारस जय क्वे याद बता दियो। धन्यवादाः। ऐ श्रोतारः, संप्रति साप्ताहिकी वार्ता प्रभागे प्रस्तुयते साप्ताहिकः वैश्विकः वृत्तान्तः। अशेषे जगतः साप्ताहिकी वार्ता आदाय उपस्थिता अस्ति अस्मदीय सहयोगिनी सुषमा शर्मा। भारत देशेन सुरक्षा कारणान् आलक्ष्य कनाडा देशीय नागरिकाणां कृते ई पारगमन पत्र सेवाः अस्थायी रूपेण निलंबिताः जाताः। राज्यसभायां महिला आरक्षण विधेयके चर्चा जाता। लोकसभायां विभिन्न दलीय सदस्याः चंद्रयान तृतीय इति मिशन सुसफलतायै वैज्ञानिकाः अभिनन्दिताः प्रशंसिताः च। राष्ट्रपतिना श्रीमती द्रौपदी मुर्मूवर्येण ग्रेटर नोएडा क्षेत्रे इंडिया एक्सपो सेंटर मार्ट च इत्येतयोः स्थलयोः प्रथम उत्तर प्रदेश अन्ताराष्ट्रिय व्यापार शो इति शुभारम्भितः। प्रियाः श्रोतारः, कार्यक्रमस्य नूतनतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कृतज्ञतां प्रकटयामः। भवन्तः कार्यक्रम सम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं च प्रार्थ्यन्ते। अस्माकं ईमेल संकेतो वर्तते sanskritsaptahiki@gmail.com इति। साम्प्रतं तु समागतास्ति अस्य अंकस्य विरामवेला। प्रयाणाय च सम्प्रति अनुज्ञापयन्तु भवन्तः। आगामि सप्ताहे नवमेकं रंजकं अंकमादाय यथासमयं पुनर्मिलामः। तावत्पर्यन्तं सर्वेभ्यः सादरं अभिवादनं। भवतु तावत् शुभं मंगलं च।